श्रीशनैश्चरस्तवराजः श्रीशनैश्चरस्तोत्रम् श्रीगणेशाय नमः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरक्षेमं चकार स्तवमुत्तमम्। शिरो में भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कंधो संवृतकः पातु भुजो मे भयदोऽवतु। शरीर में हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः। रक्ष्यामेतां पठे नित्यं शरीरनाम बलर्युतां। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः। शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः। शिखी कंठे निभो शीलस् छाया हृदयनन्दनः। कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः। दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः। नीलांशुः क्रोधनो रौद्रो दीर्घशंश्रुर्जटाधरः। मन्दो मन्दगतिः खञ्जो तृप्तः संवृतको यमः। ग्रहराजः कराली च सूर्यपुत्रो रविः शशि। कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः। केतुर्देव पतिर्बाहु कृतान्तो नैऋतस्तथा। शशि मुरुत्कुबेरश्च ईशानः सुर आत्मभुः। विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः। कर्ता हर्ता पालिता राजभुग्राज्यदायकः। छायासुतः श्यामलांगो धनहर्ता धनप्रदः। कूरकर्म विधाता च सर्वकर्मावरोधकः। तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः। ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः। स्थिरासनः स्थिरगतिर्महाकायो महाबलः। महाप्रभो महाकालः कालात्मा कालकालकः। आदित्यभयदाता च मृत्युरादित्यनन्दनः। शतभिरुक्षदयिता त्रयोदशी तिथि प्रियः। तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः। योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः। शमी पुष्पप्रियः श्याम स्त्रैलोक्याभयदायकः। नीलवासा क्रिया सिन्धुर् नीलाञ्जनयच्छविः। सर्वरोगहरो देवः सिद्धो देवगणस्तुतः। अष्टोत्तरशतं नामां शौर्यच्छायासुतस्य यः। पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम्। कृत्वा पूजां पठे मृत्यो भक्तिमान्यः स्तवं सदा। विशेषतः शनिदिने पीडा तस्य विनश्यति। जन्मलग्ने स्थितिर्वापि गोचरे कूरराशिके। दशासु च गते सौरो तदा स्तवमिमं पठेत्। पूज्येद्यः शनिं भक्त्या शमी पुष्पाशताम्बरः। विधायः लोहप्रतिमां नरो दुःखादिमुच्यते। बाधायान्ये ग्रहाणां च यः पठेत् तस्य नश्यति। भीतो भयादिमुच्येत बद्धो मुच्येत बन्धनात्। रोगी रोगादिमुच्येत नरः स्तवमिमं पठेत्। पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः। नारद उवाच स्तवं निश्मय पार्थस्य प्रत्यक्षो भूत शनैश्चरः। दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा। ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरक्षेमं चकार स्तवमुत्तमम्। शिरो में भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति।
घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरिर्नाम बलर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः सौरिः सनश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखी कंठे निभोशीलस् छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घसंसृर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवृतको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देव पतिर्बाहु कृतान्तो नैऋतस्तथा शशिमुरुत्कुबेरश्च ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालिता राजभुग्राज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः कूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथि प्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्याम स्त्रैलोक्याभयदायकः नीलवासा क्रियासिन्धुर् नीलाञ्जनयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नामां सौरेच्छायासुतश्रियः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठे मृत्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे कूरराशिके दशासु च गते सौरो तदा स्तवमिमं पठेत् पूज्येद्यः शनिं भक्त्या शमी पुष्पाशताम्बरः विधायः लोह प्रतिमां नरो दुःखादिमुच्यते बाधायान्ये ग्रहाणां च यः पठे तस्य नश्यति भीतो भयादिमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निश्मय पार्थस्य प्रत्यक्षो भूत सनश्चरः दत्त्वा राज्ञे वरः कामं सनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकार स्तवमुत्तमम् शिरो में भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मन्दगतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं
सौरिर्नाम बलर्युतां सुखी पुत्री चिरायुश्च सौभवेन्नात्र संशयः सौरिः सनश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखी कंठे निभोशीलस् छाया हृदय नंदनः कालदृष्टिः कोटराक्षः स्थूलरोमावली मुखः दीर्घो निर्मांस गात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घ संसृर्जटाधरः मंदो मंद गतिः खंजो तृप्तः संवृतको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिका सुतः केतुर्देव पतिर्बाहु कृतान्तो नैऋतस्तथा शशि मुरुत्कुबेरश्च ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालिता राजभुग्राज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः कूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथि प्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्याम स्त्रैलोक्याभयदायकः नीलवासा क्रिया सिंदूर नीलाञ्जनयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नामां सौरेच्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठे मृत्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे कूरराशिके दशासु च गते सौरो तदा स्तवमिमं पठेत् पूज्येद्यः शनिं भक्त्या शमी पुष्पाशताम्बरः विधायः लोह प्रतिमां नरो दुःखादिमुच्यते बाधायान्ये ग्रहाणां च यः पठे तस्य नश्यति भीतो भयादिमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निश्मय पार्थस्य प्रत्यक्षो भूत सनश्चरः दत्त्वा राज्ञे वरः कामं सनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरश्येमं चकार स्तवमुत्तमम् शिरो में भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे भीषणः पातु मुखं बली मुखोऽवतु स्कंधो संवृतकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मंद गतिः पातु कृष्णः पातौखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरिर्नाम बलर्युतां सुखी पुत्री चिरायुश्च सौभवेन्नात्र संशयः सौरिः सनश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखी कंठे निभोशीलस् छाया हृदय नंदनः कालदृष्टिः कोटराक्षः स्थूलरोमावली मुखः
दीर्घो निर्मांस गात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घ संसृर्जटाधरः मंदो मंद गतिः खंजो तृप्तः संवृतको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिका सुतः केतुर्देव पतिर्बाहु कृतान्तो नैऋतस्तथा शशि मुरुत्कुबेरश्च ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालिता राजभुग राज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः कूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथि प्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्प प्रियः श्याम स्त्रैलोक्याभयदायकः नीलवासा क्रिया सिंदूर नीलाञ्जनयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नामां सौर्यच्छायासुतः श्रियः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठे मृत्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे कूरराशिके दशासु च गते सौरो तदा स्तवमिमं पठेत् पूज्येद्यः शनिं भक्त्या शमी पुष्पाशताम्बरः विधायः लोह प्रतिमां नरो दुःखादिमुच्यते बाधायान्ये ग्रहाणां च यः पठे तस्य नश्यति भीतो भयादिमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निश्मय पार्थस्य प्रत्यक्षो भूत सनश्चरः दत्त्वा राज्ञे वरः कामं सनिश्चान्तर्दधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः सनश्चरस्येमं चकार स्तवमुत्तमम् शिरो में भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कंठ निभः श्रुति घ्राणं मे भीषणः पातु मुखं बली मुखोऽवतु स्कंधो संवृतकः पातु भुजो मे भयदोऽवतु शौरिर मे हृदयं पातु नाभिं सनश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादो मंद गतिः पातु कृष्णः पातौखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलर्युतां सुखी पुत्री चिरायुश्च सौभवेन्नात्र संशयः शौरिः सनश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखी कंठ निभो शीलस् छाया हृदय नंदनः कालदृष्टिः कोटराक्षः स्थूल रोमावली मुखः दीर्घो निर्मांस गात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घ संसृर्जटाधरः मंदो मंद गतिः खंजो तृप्तः संवृतको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिका सुतः केतुर्देव पतिर्बाहु
कृतान्तो नैरितस्तथा शशिमुरुत्कुबेरश्च ईशानः सुर आत्मभुः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालिता राजभुग्राज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः कूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथि प्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्याम स्त्रैलोक्याभयदायकः नीलवासा क्रिया सिन्दूर नीलाञ्जनयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नामां सौरेच्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठे मृत्यो भक्तिमान्यः स्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे कूरराशिके दशासु च गते सौरो तदा स्तवमिमं पठेत् पूज्येद्यः शनिं भक्त्या शमी पुष्पाशताम्बरः विधायः लोह प्रतिमां नरो दुःखादिमुच्यते बाधायान्ये ग्रहाणां च यः पठे तस्य नश्यति भीतो भयादिमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगादिमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निश्मय पार्थस्य प्रत्यक्षो भूत शनश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा इति श्री शनैश्चर स्तोत्रम्